ॐ दुर्गादेवे नमः दुर्गास्तोत्र दुर्गे दुर्गप्रदेशेषु दुर्वाररिपुमर्दिनी मर्दयित्रि रिपुश्रीणां रक्षां कुरु नमस्तु ते देवालये दुर्गे अरण्ये पर्वते जले सर्वत्रोपगते दुर्गे दुर्गे, दुर्गे रक्ष नमस्तु ते दुःस्वप्नेदर्शने घोरे घोरे निष्पन्नवन्दने महोत्पाते च नरके दुर्गे रक्ष नमोस्तु ते व्याघ्रोरगवराहानि निर्हादिजनसङ्कटे ब्रह्मविष्णुस्तुते दुर्गे दुर्गे रक्ष नमोस्तु ते खेचरा सर्वं भूचराश्चातिरोहिता ये त्वं समाश्रितास्त्वां त्वां दुर्गे रक्ष नमस्तु ते कंसासुरपुरे घोरे कृष्णरक्षणकारिणी रक्ष रक्ष सदा दुर्गे दुर्गे रक्ष नमस्तुते अनिरुद्धस्य रुद्धस्य दुर्गे बाणपुरे पुरात् वरदे त्वं महाभूरे दुर्गैरक्ष नमोस्तु ते देवद्वारे नदीतीरे राजद्वारे च सङ्कटे पर्वतारोहणे दुर्गे दुर्गे दुर्गैरक्ष नमोस्तु ते दुर्गापञ्जरमेतत्तु दुर्गासारसमाहितं दं नं पठनस्तार यद्दुर्गा नात्रकार्याविचारण